संस्कृताय सम्प्रति वार्ताः श्रूयन्ताम्। नूतनः कार्यनिर्वहणाधिकारी नवदेहली भारतस्य विप्रो नाम्न्याः तंत्रज्ञान संवहन संस्थायाः नूतन मुख्य कार्यनिर्वहणाधिकारिरूपेण श्रीनिवास पल्लियः नियुक्तो वर्तते। श्रीनिवासवर्यः गतेभ्यः 32 वत्सरेभ्यः संस्थायाः सम्बन्धे वर्तते। द्विनवत्यधिकनवशतोत्तरसहस्रतमे वत्सरे सः व्यवस्थापकरूपेण संस्थां प्राविशत्। तदनु नैकेषु उन्नतपदेषु कार्यं निरवहत्। निकटपूर्वमुख्य कार्यनिर्वहणाधिकारी टेली डेल्लापोर्टः त्यागपत्रम् अदात्, अतः तत्स्थाने श्रीनिवासो नियुक्तो विद्यते। यूक्रेन आक्रमणं कियेव रष्यादेशस्य नियन्त्रणे विद्यमानस्य झपोरिझिह्वा अणुशक्ति स्थावरस्य 6 रियाक्टर मध्ये एकस्योपरि यूक्रेन ड्रोन त्रयेण आक्रमणम् अकरोत्। एतेन बृहत् प्रमाणे परमाणुवाघातो भवेत् इति आतंको अवर्धत। विश्वसंस्थाया अंतर्राष्ट्रीय परमाणु शक्ति संस्थाय महानिर्देशक रफेल मरियानो ग्रास्पोवर्य एक्स स्थाने एतद्विषयं स्पष्ट्यकरोत्। यूक्रेन सैन्यस्य ड्रोन साधनानि भानुवासरे आक्रमणम् अकुर्वन् इति अणुस्थावर केन्द्रस्य अधिकारिणो असूचयत्। 2022 नवेम्बरतः स्थावरोपरि प्रवृत्तं प्रमुख आक्रमणम् एतत् गंभीरं परमाणुआघातं रोद्धुं पंचतत्त्वानि रूपितान्याश। षष्ठे घटके संजातहानिः परमाणु सुरक्षतायाः उपरि कमपि परिणामं न अजनयत्। एतत् गंभीरम् आक्रमणं भूत्वा रियाक्टर व्यवस्थायाः नाशे समर्थ इति IAEA अवदत्। केन्द्रराज्ययोर्मध्ये संघर्षो मास्तु। नवदेहली केन्द्रसर्वकारं विरुध्य राज्यसर्वकाराः न्यायालयं गच्छन्तः सन्ति इति ज्ञायते इति सर्वोच्चन्यायालयो उक्त्वा केन्द्रराज्यानां मध्ये संघर्षो न भवेत् इत्यपि असूचयत्। क्षाम परिहारं विमोचयितुं केन्द्रसर्वकाराय निर्देशनं प्रदातुं कर्णाटक सर्वकारः सर्वोच्चन्यायालयं प्रति आवेदनं प्रादात्। एतद् विचारणवेलायां सर्वोच्च न्यायालयो एवम् असूचयत्। सोमवासरे कर्णाटक सर्वकारस्य आवेदनसम्बन्धे प्रथम विचारणायां न्यायमूर्ति BR गवाणी न्यायमूर्ति संदीप मोहन युक्तं न्यायपीठं केन्द्र सर्वकाराय सूचनां दातुं सिद्धा अभवत्। तदा सालिसिटर जनरल सप्ताहद्वये न्यायालयं प्रति केन्द्रस्य प्रतिक्रिया समर्पयिष्यति इति असूचयत्। इति विचारणा अग्रे सारिता। कियतः जनान् कारागारं प्रेषयन्ति। नवदेहली सामाजिक जालपुटेषु कृतारोपान् सर्वान् जनान् अपि कारागारं प्रति प्रेषयितुं न शक्यते। यदि तथैव क्रियते तर्हि निर्वाचनात् प्राक् कियतः जनान् कारागारं प्रेषयन्ति इति सर्वोच्चन्यायालयः अपृच्छत्। इतः प्राक् तमिलनाडु राज्यस्य दूरे मुर्गनाक्चो जनाः अन्तर्जालवाहिन्याम् 21-2000 वत्सरे स्टालिन्स् विरोधे आक्षेपार्हां भणितिम् अयच्छत्। अतः सः बद्धः सन् तदनु प्रतिभूः आधारेण बहिः त्यक्तः। पुनः सः निर्बन्धान् उदलङ्घयत् इति धिया बद्धः। स्वस्य बन्धनं पृष्ट्वा सः सर्वोच्चन्यायालयम् अगच्छत्। अधुना विचारणां कृत्वा सर्वोच्चन्यायालयः तस्मै प्रतिभूवम् अदात्। विचारणावसरे वैज्ञानिक संशोधनानि मनुकुलस्य हिताय एव नैकेषां जीवनानि तैः परिवर्तितानि। एवमेव एकः सामान्यः जनः अपि स्वजीवनस्य दैनिकं वृत्तान्तम् अन्तर्जालपुटे प्रकटयति। तद् अवलोक्य बहवः अधीयन्ते। भारते बहवः अन्तर्जालवाहिनीम् अवलोक्य एव महानशे पचन्ति। क्वचित्
तादृश जालपुटे आक्षेपार्ह भणितयः प्रकट्यन्ते सर्वान् बद्धुं न शक्नुमः इति न्यायपीठेन अभाने। प्रधानमंत्री स्वागतीकृतः। प्रधानमंत्री श्री नरेंद्र मोदी निर्वाचन प्रचाराय तमिलनाडु राजधानीं चेन्नई नगरीं मंगलवारे आगतः। जनाः तं पुष्पवृष्ट्या स्वागतीकुर्वन्ति स्म। अभिमानिनां संभ्रमं तथा उत्साहं च दृष्ट्वा प्रधानमंत्री तुष्टो हृष्टो भवत्। तमिलनाडु राज्ये भारतीय जनता पक्षः कतिचन स्थानानि प्राप्स्यति इति विश्वासः तस्य जातः। सर्वभक्षकाः मूषकाः मूषकबाधा अपि षट्सु इति बाधासु एकतमा अस्ति। मूषकाः यदि अन्तः प्रविशन्ति तर्हि न किमपि त्यजन्ति। सर्वभक्षकाः ते। झारखंड राज्ये धनबाद मंडले आरक्षकाः कञ्चित् मादक वस्तु चोरम् अबध्नन्। तस्य सकाशे महता परिमाणेन मादक वस्तूनि आसन्। अतः आरक्षकाः तानि वशीकृत्य स्वसंग्रहालये अस्थापयन्। एप्रिल मासस्य 6 दिनाङ्के मादक वस्तुभिः सह चोरः उपस्थापनीय इति न्यायालयः आदिशत्। तदा आरक्षकाः संग्रहागारस्य अन्तः प्रविश्य पर्यशीलयन्। तत्र मादक वस्तूनां परिमाणे ह्रासः अदर्शित्। तदा मूषकाः मादक वस्तूनि अपि अभक्षयन्निति तैः ज्ञातं। तथैव ते न्यायालयं प्रति न्यवेदयन् शर्करां तदितराभीष्टं खाद्यं वा मूषकाः अदन्ति इति अस्माभिः चिन्तितं, किन्तु मादक वस्तून्यपि खादन्ति इति सम्प्रत्येव ज्ञातम् इति आरक्षकाः न्यायमूर्तिम् इत्यवदत्। ध्वजावमानाय क्षमा याचिता। नवदेहली। मालदीव्स देशस्य प्रतिपक्षं डेमोक्रेटिक पार्टी विरुध्य कृते विषये भारतस्य ध्वजे विद्यमानम् अशोक चक्र सदृशेन जाते विवादे मालद्वीप समुदायस्य उच्चाटिता सचिवा मरियम सिंह क्षमाम् अयाचत। एषा अध्यक्षः मोहम्मद मुइज्जू पक्षस्य नायिका वर्तते। मम सद्यस्केन सामाजिक माध्यमेन यस्य कस्यापि संशयः बाधा वा जाता चेत् अहं प्रामाणिकतया क्षमां याचे इति मारियम स्वस्य एक्स विभागे वदत्। एनडीपी दत्तायां प्रतिक्रियायां स्वेन उपयुक्तं चित्रं भारतध्वजेन संयुक्तम् अस्ति इति मया ज्ञातम्। श्रोतारः अग्रेसराः। 14 क्षेत्रेषु 47,200 स्पर्धालवः। बेंगलुरु लोकसभायाः प्रथमस्तरे निर्वाचनानि 14 क्षेत्रेषु एप्रिल 26 दिनाङ्के भविष्यन्ति। नामपत्राणां प्रतिस्वीकरण प्रक्रिया सोमवासरे समाप्ता। आहत्य निर्वाचन क्षेत्रेषु 47,200 अभ्यर्थिनो वर्तन्ते। एतेषु 26,200 पुरुष अभ्यर्थिनः 21 महिला अभ्यर्थिनो विद्यन्ते। प्रथमस्तर निर्वाचनाय 58,300 अभ्यर्थिभिः 92,400 स्थानेभ्यः अभ्यर्थना पत्राणि प्रदत्तानि। 30 अभ्यर्थिनां पत्राणि क्रमबद्धानि भूत्वा 74 नामपत्राणि निर्वाचनाधिकारिभिः तिरस्कृतानि आसन्। श्रोतारः अग्रेसराः। भायन पत्रम् आगतं कोलकाता। पश्चिम बंगाल राज्ये यदि राष्ट्रीय नागरिक पंजीकरण विधेयकम् अनुष्ठाप्यते तर्हि समस्तं देशम् एव दाहयामः इति भयोत्पादक संगठनया लश्कर-ए-तोयबा नाम्न्या भायन पत्रम् आगतम् अस्ति इति केन्द्र सचिवः शान्तनु ठाकुर अब्रवीत्। बंगाली भाषया मुद्रिते पत्रे विधेयकस्य अनुष्ठापनेन इस्लाम धर्मजनाः खिद्यन्ते। तथा सति मतुव समुदायस्य यात्रास्थलं ठाकुरबारी नामकं नामावशेषं कुर्मः इति उल्लेखः वर्तते। प्रथम उद्दिश्य
पत्रम् उद्दिश्य भाषमाणः ठाकुरः पत्रं स्वीकृत्य अहम् आघातम् अन्वभवम्। मम विभागं प्रति विषयम् अवदम् इति अभाणि। पत्रे पश्चिम बंगाल राज्यस्य 24 परगणमण्डलस्य लश्कर तोय्यबा आक्षोग्रह संघटनायाः लश्कर तोय्यबा आक्षोग्र संघटनायाः सदस्याः हस्ताङ्कनं कृतवन्तः सन्ति। अहं प्रामाणिकोऽभ्यर्थे मैसूरु कन्नडान्दोलनकर्ता वाटाल नागराजः अब्रवीत् अहं लोकसभा स्थानस्य अभ्यर्थे बेंगलुरु नगरे अहं निर्वाचने योत्से धनं न व्ययीकरिष्यामि। अन्ये धनबलेन विजयं प्राप्तुम् इच्छन्ति। अहं प्रामाणिकः, अतः प्रजाः मह्यं मतं दत्त्वा विजयिनं कुर्वन्तु इति। मोदी पराभवश्चीनस्य वाञ्छिततमः डॉक्टर वी.डी. हेगड़े मैसूरु। चीन देशो भारताय ईर्ष्यति। चीन देशो भारताय ईर्ष्यति। ईर्ष्यायाः कारणानि बहूनि सन्ति। ईर्ष्यायाः कारणानि बहूनि सन्ति। अन्ताराष्ट्रीय स्तरे भारतस्य यशः प्रथममानं कारणेषु मुख्यं चीन देशो भारतं बलीयः कर्हि चिन्नादिदृक्षते। एशिया भूभागे चीन देशो विशिष्यते। तत्स्थाने अमेरिका प्रभृतिभिः देशैः आदिश्यमानं भारतं विलोक्य चीना देशो निद्रा दरिद्रीकृता इति एव वक्तव्यम्। मोदीवर्यो भारतस्य बलवत्तमो नेता समुदितः, अतः एव भारतमपि बलवत्तमं जातं जायते इति चेति तच्चिन्तनं। पाक देशावस्तव्या अपि मोदीवर्यस्य वर्चस्वितां सौराज्यं च श्लाघन्ते इति एतत्तु दुःसहम् आक्षन्तव्यं च। भारतस्य अर्थव्यवस्थां जगति तृतीयं स्थानं निनीशुर्मोदीवर्यः कथं चीनस्य दयितो भवेत्। भारते लोकसभा निर्वाचनानि एतेषु द्वित्रेषु मासेषु सम्पत्स्यन्ते। सर्वेक्षणानि मोदी दिग्विजयं घोषयन्ति सन्ति। एतदपि दुःसहं येन केन प्रकारेण मोदीवर्यं पदाच्चावयितुं यत्नो विधेयः। तदर्थे भारतम् अधिवसन्तो मोदी विरोधिनः साहाय्यं याचमानाः सन्ति। ये चीन विधेयाः ते भारतहितं पृष्ठतः कृत्वा मोदी विरोधम् एव त्वसिधाईशिततमं मन्यन्ते। भारतस्य प्रजाप्रभुत्वे देशान्तराणाम् अवाञ्छितः प्रवेशः अनर्थकर एव। चीन देशो न केवलं मोदी पराभवं सर्वत्र भारत पराभवम् अपि इच्छति इति मोदी विरोधिनः जानन्तु। भारतेन चीन विधेयेन सर्वदा भवितव्यम् इति नाभ्युपगम्यते। प्रिय श्रोतार, अद्यतनीय वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनव वार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। नमः संस्कृताय।